श्री अन्नपूर्णास्तोत्रम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाञ्चलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मैक्यनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यकरी तपःफलकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी हुमाशङ्करी कौमारी निगमार्थगोचरकरी ह्योङ्कारबीजाक्षरी। मोक्षद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी। श्रीविश्वेशमनप्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। ऊर्वी सर्वजयेश्वरी भगवती माता कृपासागरी वेणी नीलसमानकुन्तलधरी नित्यान्नदानेश्वरी। साक्षान्मोक्षकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। आदिक्षान्तसमस्तवर्णनकरी शम्भोस्त्रिभावाकरी काश्मीरात्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी। स्वर्गद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरुचिता दाक्षायिणी सुन्दरी वामा स्वादुपयोधरा प्रियकरी। सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशी चन्द्रांशुबिम्बाधरी। चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। मालापुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। छत्रत्राणकरी महाभयकरी माता कृपासागरी। सर्वानन्दकरी सदाशिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरा। बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाञ्चलवंशपावनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी। मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासिता रुचिकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मैक्यनिष्ठाकरी। चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यकरी तपः फलकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी हुमाशङ्करी। कौमारी निगमार्थगोचरकरी ह्योङ्कारबीजाक्षरी। मोक्षद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी। श्रीविश्वेशमनप्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। ऊर्वी सर्वजयेश्वरी भगवती माता कृपासागरी वेणी नीलसमानकुन्तलधरी नित्यान्नदानेश्वरी। साक्षान्मोक्षकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। आदिक्षान्तसमस्तवर्णनकरी शम्भोस्त्रिभावाकरी काश्मीरा त्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी। स्वर्गद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरुचिता दाक्षायिणी सुन्दरी वामा स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशी चन्द्रांशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। मालापुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। छत्रत्राणकरी महाभयकरी माता कृपासागरी सर्वानन्दकरी सदाशिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरा बान्धवा शिवभक्ताश्च। स्वदेशो भुवनत्रयम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाञ्चलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासितारुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मैक्यनिष्ठाकरी चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यकरी तपः फलकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी हुमाशङ्करी कौमारी निगमार्थगोचरकरी ह्योङ्कारबीजाक्षरी। मोक्षद्वारकवाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी। श्रीविश्वेशमनप्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। ऊर्वी सर्वजयेश्वरी भगवती माता कृपासागरी वेणी नीलसमानकुन्तलधरी नित्यान्नदानेश्वरी। साक्षान्मोक्षकरी सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। आदिक्षान्तसमस्तवर्णनकरी शम्भोस्त्रिभावाकरी काश्मीरा त्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी। स्वर्गद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी। मातन्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरुचिता दाक्षायिणी सुन्दरी। वामा स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशी चन्द्रांशुबिम्बाधरी। चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। माला पुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। छत्रत्राणकरी महाभयकरी माता कृपासागरी। सर्वानन्दकरी सदाशिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरा। बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम्। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी। निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी। प्रालेयाञ्चलवंशपावनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी। मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरी। काश्मीरागरुवासिता रुचिकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। योगानन्दकरी रिपुक्षयकरी धर्मैक्यनिष्ठाकरी। चन्द्रार्कानलभासमानलहरी त्रैलोक्यरक्षाकरी। सर्वैश्वर्यकरी तपः फलकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। कैलासाचलकन्दरालयकरी गौरी उमाशङ्करी। कौमारी निगमार्थगोचरकरी ओङ्कारबीजाक्षरी। मोक्षद्वारकवाटपाटनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरी। लीलानाटकसूत्रखेलनकरी विज्ञानदीपाङ्कुरी। श्रीविश्वेशमनःप्रसादनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। ऊर्वी सर्वजयेश्वरी भगवती माता कृपासागरी। वेणी नीलसमानकुन्तलधरी नित्यान्नदानेश्वरी। साक्षान्मोक्षकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। आदिक्षान्तसमस्तवर्णनकरी शम्भोस्त्रिभावाकरी। काश्मीरा त्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी। स्वर्गद्वारकपाटपाटनकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। देवी सर्वविचित्ररत्नरुचिता दाक्षायिणी सुन्दरी। वामा स्वादुपयोधरा प्रियकरी सौभाग्यमाहेश्वरी। भक्ताभीष्टकरी सदा शुभकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। चन्द्रार्कानलकोटिकोटिसदृशी चन्द्रांशुबिम्बाधरी। चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी। मालापुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। छत्रत्राणकरी महाभयकरी माता कृपासागरी। सर्वानन्दकरी सदाशिवकरी विश्वेश्वरी श्रीधरी। दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी। भिक्षां देहि कृपावलम्बनकरी मातन्नपूर्णेश्वरी। अन्नपूर्णे सदा पूर्णे शंकर प्राणवल्लभे। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरा। बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते।